सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। कालभैरवाष्टकम् अष्टमः श्लोकः। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासी लोकपुण्य पापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिका पुराधिनाथ कालभैरवं भजे। यः भूतगणानां नायकः, यः विशालकीर्तिदायकः, यः काशीनिवासिनां जनानां पुण्यश्च पापानां शोधकः, यः नीतिमार्गनिपुणः, यः पुराणपुरुषः, यः अखिलजगतः स्वामी, तं काशिकापुराधिनाथं कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं शोकमोहलोभदैन्य शोकतापनाशनं ते प्रयान्ति कालभैर वाङ्घ्रिसन्निधिं ध्रुवं। मनोहरं ज्ञानमोक्षसाधकम् अनेकान् पुण्यान् वर्धमानं दुःख मोह लोभ दैन्यान् कोपतापान् विनाशमानं कालभैरवाष्टकं यः पठति सः निश्चयेन देवसान्निध्यं याति इति।